पढ़ो नमानी प्रबदिध निपतिता स्मरथ थो थे वरद कथय तो गुणकथ शरथ थो ये भक्तायि खलु रम थे परमो ने आह तल्याण मे समी गर्व पहला शैतान कदा क्लेशतम कष्टम दव चरण सेवा रस भरेपि अनाशक्तम चित्तम भवदि पद विष्णु गुरु धय्या भवता 보제 स्मरण रसिको नामनि वहानकौ आयोग आयोग गुहजन विवत्यामी विजने कृपा ते ज्यादा सेत की मव नगीला प्यम तनु ब्रदाम प्रशमन दशा नामकी अधि नाके लोगे स्मिल अनिश्चय शोका पिरके भवद्भक्ता मुक्ता शुगगतिम् अशक्ता विदधते मुनिप्रौढारूढा जगदि खलु कूढ मगधय भवत्पादाम्भोज स्मरणविरुचो नारथमुख शरन्धि स स्वैनौ सधध परिनिर्पादपरशेत् सधानत्वैध प्रसरपरिमग्न किमपरं भवद्भक्तिस्पीधा भवतु मम सैव प्रसमयेत् अशेषक्लेशौ गौ नखलु हृदि सन्थेकणिका नशे व्यासस्योक्तिदशभजनो नैकमवश भवेन्मित्यारत्य पुरुषभजनप्रायमगिनं भवत्पतिस्तावत् प्रमुखमधुराद्वगुणरसात् किमप्यारूढाशेदखिल परितापप्रशमनी पुनश्चाङ्गन्ते विमलपरिबोधोदयमिन महानधात्वैनौ दिशदि किमदप्रात्यमपरं वितूयक्लेशान्मे गुरुशरणयुग्मं त्रितरसं भवत्येत्रप्राप्तौ करमविषधे पूजनविधौ भवल्मूर्त्या लोके नयनौ अदते पादतुलसी परिग्राणे क्राणं श्रवणमभिते चारुचरिते प्रभूथा दिव्यादि प्रसभचलिते मामगहृदि त्वदीयं तत्रूपं परमरसचित्रूपमुदीयात् उदयत् रोमाजकलितबहुहर्षाश्रु देवः यथा विस्मर्यासं दुर्बसमबीड परिभवान मारुत के हाथी सत्वाही कलु परांजो भी सुगिन है बावत से ही शौयम सुबाहो परिध प्याश की मितों आगे दिस्ते मारुत वरद कदाबारो प्रसामयल बावत जडिदि गुरुमां कं सदमन किमुक्तैर्भूयोऽभि तव हि करुणा यावदुदियात् अघं तावद्धेव प्रगिदविविधार्थप्रलभित पुरक्लृप्ते पादे वरद तव नेष्यामि दिवसान् യം നദി നിഷേവ വിരചയ നാരായണ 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 നാരായണനാരായണ നാരായണ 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 ായണ നാരായണ നാരായണ നാരായണ